सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो ज्यायागिश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहाभवात् पुनः। ततो विश्वम् व्यक्रामत् साशनानशने अभि। तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत। पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत।